शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। विष्णुं विष्णुर्विषट्स्कारभूतभव्यभव प्रभुः भूतकृभुक्तभूद्भावो भूतात्मभूतभावनः भूतात्मा परमात्मा च मोक्तानां परमागतिः अव्ययः पुरुषः साक्षिक्षेत्रज्ञोऽक्षर एव च योगयोगविदं नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमन् केशवः पुरुषोत्तमः सर्वशिवस्थाणुभूतदीनधीरव्ययः सम्भव भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराख्यो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुष्यस्तविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतो कृष्णलोहिताख्यः प्रतर्तनः प्रभूतस्त्रीककुद्वाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वर विक्रमी धनी मेधावी विक्रमः क्रमः अनुतो मधुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अहं स्वाम्बश्चरो व्यालः प्रत्ययः सर्वदर्शनः अधस्वर्वेश्वर सिद्ध सिद्ध सर्वादिरच्युतः वृषा कपिरमेयात्म सर्वयोगविनिष्पतः वसुर्वसुमनः सत्यः समात्मः संवित्तस्म अमोघः पुण्डरीकाख्यो वृषकर्मा वृषाकृतिः रुद्रबहुशिरा बभ्रुवि सोयोनिः शुचिस्रवः अमृतः शाश्वतस्थाणुर्वराहुरोहमातापः सर्वगः सर्वविज्ञानुर्विश्वक्सेन जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविक्तविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्बृहश्चतुर्दष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जुगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रवामनः प्रांशुरमोघः शुचिरुजितः अतिद्रः संग्रहः सर्गधृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रिये महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमन्मेयात्मा महादिदृक् महेश्वासो महिर्भर्ता श्रीनिवासः शताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाङ्गपतिः मरीचिर्दमनोहंसः सुपर्णभुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धातः सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रोगी वाचस्पतिरुदारधिः अग्रणी ग्रामणिः श्रीमन्न्यायो नेता समीरणः सहस्रमूर्धा विश्वत्मा सहस्राख्यः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहसंवर्तको वह्निर्नीलधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्दिवुः सतर्कतः सकृतः साधुर्जननारायणो नरः असंख्ययो प्रमेयात्मा विशिष्टः शिष्टकृच्छिषुः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्सपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजदुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रशुर्भास्करदितिः अमृतांशुध्वभो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः
भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्तत्वं कामः कामप्रदः प्रभुः योगादिकृत्यो गोवर्तो नैकमायो महासनः अदृश्य व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टविशिष्टः शिष्टेष्टः शिखण्डिनहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदवासवानुजः अपाङ्निधिरधिष्ठानमप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दधरो धूर्यवरदो वायुवाहनः वासुदेव बृहन्नाभानो रादिदेवः पुरन्धरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः सतार्वर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाख्यः पद्मगर्भः शरीरभृत् महदिरोद्धवृधात्मा महाख्यो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हरिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवंशमितिञ्जयः विख्यरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवः ख्यवणो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गृहः व्यवसाय व्यवस्थानः संस्थानः स्थानदध्रुवः परधिः परमस्पष्टः तुष्टः पुष्टशुभेक्षणः राम विराम वीरजो मार्गे नायोन्ययो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरध्योक्षजः ऋतुः सुदर्शनः कालः परमेष्टिपरिग्रहः उग्रः संवत्सरो दक्षो विश्राम विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकाशो महाभागो महाधनः अनिर्वण्णः स्थाविष्टो भूर्धमयूपमहात्मः अनिर्वणः स्थाविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमा क्षम समीहनः यज्ञयुजो महेजश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञ ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः बृहत् मनोहरो जितक्रोधी वीरबाहुर्दारणः स्वापनः शोभशो व्यापी नैकात्मनैककर्मकृत् वश्चरवश्चलोवश्चिरत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सद्गर्मक्षरमा धर्मगुप्धर्मकृद्धर्मी सतसत्क्षरमक्षरम् अभिज्ञता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्तस्तः सिंहभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्मरः उत्तमरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूद्भूद्भुक्त्रं कपीन्द्रो भूरिदक्षोमपोमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयोजयः सत्यसन्धो दासर्हः शाश्वतापतिः जीवो विनयिता साखी मुकुन्दोमितविक्रमः अम्भोनिधिरनक्तात्मा महोदधिशयन्तकः अजो महार्हसौभाव्योजिता मित्रप्रमोदनः आनन्दानन्दनं दद्य सत्यधर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञ मेदिनीपतिः त्रिपस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहन गुप्तश्चक्रगदाधरः वेदः सङ्गजित् कृष्णो दृढशङ्कर्षुणाच्युतः वरुण वारुण वृक्ष पुष्कराख्यो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसुततमः सुधन्वा खडं परश्रुदारुण द्रविणपदः दिवः स्वकुसर्वदुग्ध्यश्च वाचस्पतिर्यजिनिजः त्रिसामसामगः सामनिर्वाणं भेषजं धिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं
शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलशयः गोहितगोपतिर्गोप्ता वृषभाख्यो वृषप्रियः अनिर्वर्ति निवृत्तात्मा संक्षिप्तक्षेमकृच्छिवः श्रीवश्चवख्या श्रीवासः श्रीपतिः श्रीमताङ्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः सौख्यः शोङ्गः शताङ्नन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा शक्तिच्छिन्न संशयः उदीन्नः सर्वतश्चक्षुर्नानीशः शाश्वतस्थिरः भूषयभूषणभूतिवशोकः शोकनाशनः अचिस्मानश्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धप्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिः विरः सूरिः सुरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुन् पुरनन्ता धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायोज्य महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिस्तोत्रप्रियः पुनः पुरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वासुरेता वसुप्रदः वसुप्रदो वसुदेव वसुर्वसुवनाहविः सद्गतिः सत्कृतिः सदा सद्भूतिः सत्परायणः सुरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतावासो वसुदेवः सर्वासो निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिदीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्त सतर्मूर्तिशताननः एकोनैकः स्तवकः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथ माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी विरहाभिशमः शून्यघृता क्षीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधामेधजो धन्यः सत्यमेधधराधरः तेजोवृषद्युतिधरः सर्वशस्त्रभूताङ्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्देवीदेकपात् समावर्तो निवृत्तात्मा दुर्जय दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतं तुष्टं तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दरत्ननाभः सुलोचनः अर्कोबाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जनः पावनो लीलः अमृतो समृत वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुबङ्ग्रो स्वत्तसाणुरन्ध्रनिसुन्दनः सहस्रार्चिं सप्तजिह्वः सप्तधा सप्तवाहनः अमूर्तनघोचिन्त्यो भयकृदु भयनाशनः अणुर्बृहकृशः स्थूलो गुणभूर्निर्गुणमहान् अधृतः सुधृतः श्वासः प्राज्ञस्य वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णवायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वशः नियन्ता नियमो यमः
सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हृतबुद्धिभिः रविवलोचनः सूर्यः सविता रविलोचनः अनन्तो हूत भोक्ता सुखादो नैकजाग्रजः अनिर्वणः सदामर्षलोकधिष्ठानमद्भुतः सराश्चनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृश्चस्तिः स्वस्ति भूक् स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्रिविक्रमोर्जितशासनः शताब्दीयः शतशब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षिणः क्षमिणाम्बरः विद्यतमवित्तभयः पुण्यश्रवणकीर्तनः उत्तरणो दुष्कर्तृः पुण्यदुःस्वप्ननाशनः विरहरक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तसृजतमन्युर्वयापहः चतुरस्रोगविरात्मा विदिशो वैदिशो दिशः अनादिर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्म जन्माधिर्भ्रम भीमपराक्रमः आधारनिलयोद्धता पुष्पहासः प्रजागरः ऊर्ध्वगः सप्तथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदैत्यात्मा जन्म मृत्युजरागतिः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदैत्यात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञपतिर्यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञ यज्ञभुक्यज्ञसाधनः यज्ञन्तकृद्यज्ञगृह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैख्यानः सामगायनः देवकीनन्दनः स्रष्टाक्षितिसः पापनाशनः शङ्खभ्रूर्नन्दकी चक्रिसारङ्गधन्वगदाधरः रथाङ्गपाणिरक्षुभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमालिगदी सारङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायण विष्णुर्वासुदेवो विरक्ष्यतु श्रीवासुदेव विरक्ष्यतु ॐ नमः इति।